अस्य श्री शीतलास्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोट कनिवृच्छध्ये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्तां दिगम्बरां मार्जनी कलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेति यो ब्रूयाद्धाः पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। शीतले शीतले चेति यो ब्रूयाद्धाः पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। शीतले शीतले चेति यो ब्रूयाद्धाः पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्वामुदकमध्ये तु ध्यात्वा सम्पूजयन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषुः पुंसस्त्वां माहुर्जीवनौषधं। शीतले तनुजान् रोगान् ऋणां हरसि दुस्त्वजान् विस्फोटकविधीनानां त्वमेकामृतवर्षिणीं गलगण्डग्रहारोगाये चान्ये दारुणान् नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संशयं न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिहृन्मध्य संसितां यस्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत्थ सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गा विनाशाय परं स्वस्तन्यनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पता शीतले त्वं जगद्धात्री शीतालाया नमो नमः। रासभोगर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनाश्चैव दूर्वाकन्धनिकृतनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलार्जुन जायते। शीतालाष्टकमे वेदं न देयं यस्य कश्चिचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। इति श्रीस्कान्दपुराणे इति शीतलाष्टकं समाप्तं। श्रीमात्रे नमः।